उमाकालकारदाय कारितार्थप्रदायिने श्रीगिरीशाय देवाय मल्लिनाथाय मङ्गलम्। सर्वमङ्गलरूपाय श्रीनगेन्द्रनिवासिने गंगाधराय नाथाय श्रीगिरीशाय मङ्गलम्। सत्यानन्दस्वरूपाय नित्यानन्दविधायने सत्याय श्रुतिगम्याय श्रीगिरीशाय मङ्गलम्। मुक्तिप्रदाय मुख्याय भक्तानुग्रहकारिणे सुन्दरेशाय सौम्याय श्रीगिरीशाय मङ्गलम्। श्रीशैलेशिखरेश्वरं गणपतिं श्रीहटकेशं पुनसारङ्गेश्वरबिन्दुतीर्थममलं घण्टार्कसिद्धेश्वरम्। गंगां श्रीभ्रमराम्बिकां गिरिसुतामारामवीरेश्वरं शङ्खं चक्रवराहतीर्थमनिशं श्रीशैलनाथं भजे। हस्ते कुरङ्गं गिरिमध्यरङ्गं शृङ्गारिताङ्गं गिरिजानुषङ्गं मूर्धेन्दुगङ्गमदनाङ्गभङ्गं श्रीशैललिङ्गं शिरसा नमामि। सत्यानन्दस्वरूपाय नित्यानन्दविधाने सन्ध्याय श्रुतिगम्याय श्रीगिरीशाय मङ्गलम्। हस्ते कुरङ्गं गिरिमध्यरङ्गं शृङ्गारिताङ्गं गिरिजानुषङ्गं मूर्धेन्दुगङ्गमदनाङ्गभङ्गं श्रीशैललिङ्गं शिरसा नमामि। థ్యాంక్స్ ఫర్ వాచింగ్. వీడియో నచ్చితే లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని అప్డేట్స్ కోసం బెల్ ఐకాన్ ట్యాప్ చేయండి. ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ సో మచ్. బై బై. హ్యావ్ ఏ గుడ్ డే.